नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने कर्मणि प्रयोग में विधिलिंग लकार का प्रयोग कैसे करना है इसके बारे में जानकारी प्राप्त की। इस बार हम एक नए विषय के बारे में जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं विधिलिङ् लकारे कर्तरि कर्मणि च प्रयोगान् ज्ञातवन्तः। साधवः सदुपदेशं कुर्युः। साधुभिः सदुपदेशः क्रियेत। सर्वे पापकार्याणि त्यजेयुः। सर्वैः पापकार्याणि त्यज्येरन्। गावः तृणानि चरेयुः। गोभिः तृणानि चर्येरन्। एतेन प्रकारेण भवन्तः अभ्यासं कृतवन्तः। कर्मणि लिङः स्थाने तव्यत् प्रत्ययान्तानामपि प्रयोगः शक्यते। तव्यत् प्रत्ययान्तानि रूपाणि एवं भवन्ति। एतानि रूपाणि तव्यत् प्रत्ययान्तानि रूपाणि। गन्तव्यं, कर्तव्यं, पठितव्यम् इति। अहमिदानीं केषाञ्चित् धातूनां लट्लकाररूपाणि वदामि। भवन्तः तेषां तव्यत् रूपाणि वदन्तु। यथा गच्छति, गन्तव्यं वदन्तु। गन्तव्यं। क्रीडति, क्रीडितव्यं। खादति, खादितव्यं। शृणोति, श्रोतव्यं। ददाति, दातव्यं। जानाति, ज्ञातव्यं। वदन्तु। ज्ञातव्यं। पृच्छति, प्रष्टव्यं। प्रष्टव्यं वदन्तु। द्रष्टव्यं। पश्यति, द्रष्टव्यं। स्मरति, स्मर्तव्यं। समीचीनं। भवन्तः रूपाणि ज्ञातवन्तः। इदानीं कर्त्रा सह अस्य प्रयोगः कथम् इति पश्यामः। शिशुना चलितव्यं, वृद्धेन पठितव्यं, सेवकेन कर्तव्यं, छात्रेण स्मर्तव्यम्। एवं प्रयोगाः भवन्ति। भवन्तः एतादृशानि वाक्यानि वदन्ति वा? अस्तु, वदामः। भवती आरम्भं करोतु। रमेशेन ज्ञातव्यम्, एतेन स्मर्तव्यम्, छात्रेण पठितव्यम्। पुनः वदतु। छात्रेण पठितव्यम्, अध्यक्षेण भाषितव्यम्, तेन वक्तव्यम्, भगिन्या स्थातव्यम्, भवत्या आगन्तव्यं। पण्डितेन वक्तव्यम्, नायकेन ज्ञातव्यम्, बालकेन सेवव्यम्, सेवितव्यम्, बालकेन सेवितव्यम्, सैनिकेन योद्धव्यम्। कर्मणि प्रयोग में जिस अर्थ में विधिलिंग लकार का प्रयोग होता है उसी अर्थ में तव्यत् प्रत्यांत रूपों का प्रयोग होता है। गंतव्यम, पठितव्यम आदि तव्यत् प्रत्यांत रूप हैं। कर्मणि प्रयोगे यदि कर्म भवति तर्हि तव्यत् रूपं तस्य लिङ्गम् अनुसरति। यथा
पश्यन्तु, अत्र त्रीणि वाक्यानि सन्ति। अत्र त्रिषु वाक्येषु अपि कर्मपदं भिन्नं भिन्नम् अस्ति। तस्य लिङ्गमपि भिन्नम् अस्ति। ग्रन्थः, वार्ता, पद्यम् इति। एतदनुसृत्य तव्यत् अपि परिवर्तनम् अस्ति। यथा ग्रन्थः पठितव्यः, वार्ता पठितव्या, पद्यं पठितव्यम्। तव्यत् प्रत्यांत रूप भी विशेषण होते हैं। आप जानते हैं कि विशेषण विशेष का लिंग अनुसरण करता है। इन उदाहरणों में उसी नियम का उदाहरण दिखाया गया है। इदानीम् एकम् अभ्यासं कुर्मः। अत्र तव्यत् प्रत्ययान्तरूपम् एकम् अस्ति। कर्तृपदम् अहमेव सूचयामि। तव्यत् प्रत्ययान्तरूपं कर्मणः अनुसारं परिवर्तते। कर्मपदानि भिन्नानि भवन्ति चेत् अस्यापि परिवर्तनं भवति एव। यथा ग्रामः गन्तव्यः, कर्तृपदं सूचयामि। वृद्धेन ग्रामः गन्तव्यः, वदन्तु। वृद्धेन ग्रामः गन्तव्यः। वाटिका, वृद्धेन वाटिका गन्तव्या। वनं, वृद्धेन वनं गन्तव्यम्। नदी, वृद्धेन नदी गन्तव्या। नगरं, वृद्धेन नगरं गन्तव्यम्। ग्रन्थालयः, वृद्धेन ग्रन्थालयः गन्तव्यः। वृद्धेन ग्रन्थालयः गन्तव्यः। पुनः वदन्तु। वृद्धेन ग्रन्थालयः गन्तव्यः। चित्रमन्दिरं, वृद्धेन चित्रमन्दिरं गन्तव्यम्। मथुरा, वृद्धेन मथुरा गन्तव्या। समीचीनम्। इदानीम् अन्यम् अभ्यासं कुर्मः। ज्ञातव्य, तेन विषयः ज्ञातव्यः। पूर्णं वदन्तु। तेन विषयः ज्ञातव्यः। श्लोकः, तेन श्लोकः ज्ञातव्यः। वार्ता, तेन वार्ता ज्ञातव्या। काव्यं, तेन काव्यं ज्ञातव्यम्। सूचना, तेन सूचना ज्ञातव्या। नियमः, तेन नियमः ज्ञातव्यः। विचारः, तेन विचारः ज्ञातव्यः। प्रभुना राज्यं पालयितव्यम्। मन्त्रिणा शासनं कर्तव्यम्। अधिकारिणा सूचना दातव्या। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? अस्तु, वदामः। भवान् आरम्भं करोतु। मात्रा भोजनं दातव्यम्। देवेन अनुग्रहः कर्तव्यम्। कर्तव्यः, कर्तव्यः। पूर्णं वाक्यं वदतु। देवेन अनुग्रहः कर्तव्यः। शम्भुना भक्तः द्रष्टव्यः। द्रष्टव्यः। शम्भुना भक्तः द्रष्टव्यः। रमेशेन हासः कर्तव्यः। बालकेन विद्यालयः गन्तव्यः। राकेशेन अध्ययनं कृतव्यः। कर्तव्यम्। राकेशेन अध्ययनं कर्तव्यम्। लतया आभरणं क्रेतव्यम्। तेन दुर्जनसहवासः त्यक्तव्यः। गोविन्दः भाषणं कर्तव्यम्। गोविन्देन भाषणं
कर्तव्यम् गोविन्देन भाषणं कर्तव्यम् भक्तेन अर्चना कर्तव्या सज्जनेन भजनं कर्तव्यम् इदानीम् अन्यविध अभ्यासं कुर्मः। पूर्वं वयं ज्ञातवन्तः यत् कर्मपदस्य लिङ्गं तव्यत् प्रत्ययान्तं रूपम् अनुसरति इति। एतेन प्रकारेण वचनमपि तव्यत् प्रत्ययान्तरूपम् अनुसरति। यथा बालेन पाठः पठितव्यः, बालेन पाठाः पठितव्याः। अस्मिन् विषये एकम् अभ्यासं कुर्मः। एतेषु वाक्येषु कर्मपदम् एकवचनान्तम् अस्ति। भवन्तः बहुवचने परिवर्त्य एतानि वाक्यानि पुनः वदन्तु। विवेकिना विचारः ज्ञातव्यः। विवेकिना विचाराः ज्ञातव्याः। छात्रेण ध्यानं कर्तव्यम्। छात्रेण ध्यानानि कर्तव्यानि। नाविकेन नौका नेतव्या। नाविकेन नौकाः नेतव्याः। नायकेन नियमः वक्तव्यः। नायकेन नियमाः वक्तव्याः। प्रसादेन पात्रं प्रक्षालयितव्यम्। प्रसादेन पात्राणि प्रक्षालयितव्यानि। प्रसादेन पात्राणि प्रक्षालयितव्यानि। प्रसादेन पात्राणि प्रक्षालयितव्यानि। मुनिना तपः कर्तव्यम्। मुनिना तपांसि कर्तव्यानि। गायकेन गीतं गातव्यम्। गायकेन गीतानि गातव्यानि। पित्रा विदेशः द्रष्टव्यः। पित्रा विदेशाः द्रष्टव्याः। वैद्येन रुग्णः सेवितव्यः। वैद्येन रुग्णाः सेवितव्याः। कुम्भकारेण घटः निर्मातव्यः। कुम्भकारेण घटाः निर्मितव्याः। कुम्भकारेण घटाः निर्मातव्याः। कुम्भकारेण घटाः निर्मातव्याः। विशेषण विशेष्य के वचन का भी अनुसरण करता है। इसका उदाहरण पूर्व अभ्यास में आपने देखा। तव्यत् प्रत्ययान्त रूपं विशेषणं भवति इति कारणतः तत् विशेष्यस्य कर्मपदस्य वचनं लिङ्गं च यथा अनुसरति तथैव विभक्तिम् अपि अनुसरति। तत् अग्रे ज्ञास्यामः। वयमिदानीम् एकं सुभाषितं शृणुमः। अर्थानाम् अर्जने दुःखम्। अर्थानाम् अर्जने दुःखम्। अर्जितानां च रक्षणे। अर्जितानां च रक्षणे। आये दुःखं व्यये दुःखम्। आये दुःखं व्यये दुःखम्। धिगर्थाः कष्टसंश्रयाः। धिगर्थाः कष्टसंश्रयाः। अर्थानाम् अर्जने दुःखम्। अर्जितानां
चरक्षणे आये दुःखं व्यये दुःखं धिगर्थाः कष्टसंश्रयाः धिगर्थाः कष्टसंश्रयाः। धनस्य सम्पादने अतीव कष्टम् अस्ति। सम्पादितस्य धनस्य रक्षणे इतोपि कष्टम्। धनस्य आये दुःखं व्ययेपि दुःखम्। अतः सुभाषितकारः वदति यत् कष्टसंश्रयाः ये अर्थाः सन्ति तान् धिक् इति। सुभाषित का अर्थ धन का संग्रह करने में भी दुख है, ऐसे धन का रक्षण करने में भी दुख है। जब धन आता है तब भी दुख होता है, जब धन का खर्च होता है तब भी दुख होता है। ऐसे धन को धिक्कार है। कश्चन वैश्यः वाणिज्यार्थं दूरदेशं गन्तुम् इष्टवान्। अतः स्वस्य वस्तूनि उष्ट्रस्य उपरि आरोप्य प्रस्थितवान्। मार्गमध्ये मरुभूमिः सम्प्राप्ता। वैश्यस्य समीपे स्वल्पः एव आहारः आसीत्। 10 दिनानि गतानि, आहारः सर्वः समाप्तः, जलमपि किञ्चित् एव आसीत्। सर्वत्र पश्यति, कुत्रापि जलमेव नास्ति। सर्वत्र सिकताः दृश्यन्ते। उग्रः सूर्यतापः पीडयति स्म। अतः वैश्यः भगवन्तं प्रार्थितवान् यत् भगवन् अन्नं जलं च दत्त्वा अनुगृह्णातु इति। पुनः दिनत्रयं समाप्तं, जलं नास्ति, अन्नमपि नास्ति। वैश्यः एकं पदमपि अग्रे चलितुं न शक्नोति। अतः सः देवमेव दूषितवान्। भोः भगवन्, भवान् भक्तप्रियः न, भवतः हृदयम् अत्यन्तं कठिनं, पातुं जलमपि न यच्छति भवान् इति। पुनः दिनत्रयं समाप्तं। वैश्यस्य हस्तयोः पादयोः शक्तिरेव नास्ति। एकं पदमपि अग्रे गन्तुं न शक्नोति। सः पार्श्वे पतितः। वैश्यस्य वाहनम् उष्ट्रः भूमौ पतित्वा दीनतया सर्वत्र पश्यति। एतत् सर्वं वैश्यः दृष्टवान्। सः स्वमनसि चिन्तितवान् यत् एषः उष्ट्रः मम साहाय्यं करोति, मम वस्तूनि एषः नयति, तथापि अहम् अस्य विषये चिन्तनमेव न कृतवान्। अतः उष्ट्रस्य विषये मया चिन्तनीयम् इति। अनन्तरं वैश्यः देवं प्रार्थितवान्, भगवन्, मम अवस्था दीना एव, मम उष्ट्रस्य अवस्था अपि बहु कष्टकरी अस्ति। अतः यदि भवान् कृपां न करोति, आवयोः द्वयोः अपि मरणं भविष्यति। अतः कृपया किमपि साहाय्यं करोतु इति। तस्मिन् समये दूरे जलस्य शब्दः श्रुतः। वैश्यः कष्टेन उत्थितवान्। शब्दम् अनुसृत्य उष्ट्रं नीतवान्। उष्ट्राय जलं दत्तवान्, स्वयमपि जलं पीतवान्। समीपे फलानि आसन्, तानि फलानि भक्षितवान्, उष्ट्रायापि दत्तवान्। एवं वैश्यः स्वस्य विषयमेव न चिन्तितवान्, उष्ट्रस्य विषये चिन्तितवान् इति कारणतः भगवान् द्वयोरपि अनुग्रहं कृतवान्। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।